প্রিয় সবাইকে আমরা পাঠ করছি ওম শ্রী পারমাত্মীতা দ্বিতীয় অধ্যায় সংখ্যায় ंथता कृपया विष्ट मश्रुपूर्णकुशन ऋषिद्धि वाक्या मुच मधुसूदना श्रीभगवानुवाच भगवान उवाच उतलो विषा मे

शङ्ख्ये द्रुणं च मधुसूदन इषुभि प्रतियुत्स्यामि उत्स्यामि पूजार्हा वरिसूदनं कुरु न हत्वा हि महानुभवा विषये वक्तुं ह लोके हत्वार्थकामं तु गुरुनि भोगान् रुधिर प्रदिग्धान् ॐ शान्ति शान्ति शान्तिः होरि ॐ दत् सत् श्रीकृष्णार्पणमस्तु सबैके आबार नमस्कार